नमस्ते प्रिय प्रेक्षकाः। अत्र ज्योतिषविषये त्रिग्रहयोगचर्चामेव अहं करोमि। अत्र त्रिग्रहयोगे केन्द्रग्रहाः सोमः, सोमपुत्रः सौम्यः, बुधः, शनिश्च भवति। अतः येषां योगे जातः नरः कीदृशः भवति इत्येव अस्मात् श्लोकात् अवगन्तुं शक्यते। श्लोकादस्मात् कल्याणवर्मा सन्देशम् अस्माकं ददाति। अस्वातन्त्र्यो विकलप्राज्ञो वाग्मी सुपूजितः क्षितिपश्च भवति नर संयोगे सौरेन्दुशशाङ्कपुत्राणां। प्रस्तुत श्लोके प्रथम वाक्यं किं भवति? सः जनः ईदृश योगयुक्तः नरः अस्वातन्त्र्यः भवति। नास्ति स्वातन्त्र्यं यस्य सः अस्वातन्त्र्यः, सः स्वतन्त्ररहितः भवति इत्यर्थः। अस्य स्वातन्त्र्यं नास्ति। पुनः सः विकलः भवति, सः वैकल्ययुक्तः भवति, सः अङ्गपरिमितियुक्तः भवति इत्यर्थः। पुनः सः नरः प्राज्ञः भवति, प्रज्ञा अस्य अस्ति इति प्राज्ञः, सः पण्डितः भवति। पुनः सः नरः वाग्मी भवति, पुनः सः नरः वाग्मी भवति, प्रशस्ता वाक् अस्य इति वाग्मी। सः सुपूजितश्च भवति, सः सुष्ठुपूजितः भवति। अस्य वाग्मित्वहेतोः प्रज्ञाहेतोः कारणात् सः सज्जनैः पण्डितैः पूजितः भवति। पुनः सः क्षितिपः भवति। क्षितिपः इत्यस्य राजा इत्यर्थः। क्षितिं पालयति इति क्षितिपः। सः स्वकर्ममेखलासु अतिनिष्णातः भूत्वा राजवत् शोभते इत्यर्थः। एषः योगः एव त्रिग्रहयोगविषये सूर्य सोम शनि योगात् सम्भवति। तादृशं मानवं नरं जनयति योगः अयं। धन्यवादः।